ओम श्री गणेशाय नमः। अथ गोसावित्री स्तोत्रम्। नारायणं नमस्कृत्य देवीं त्रिभुवनेश्वरीं गोसावित्रीं प्रवक्ष्यामि व्यासेनोक्तं सनातनीं। यस्य श्रवणमात्रेण सर्वपापैः प्रमुच्यते। गवां निःश्वसितं वेदाः सषडङ्गपदक्रमाः। शिक्षा व्याकरणं छन्दो निरुक्तं ज्योतिषं तथा। एतासामग्रशृङ्गेषु इन्द्रविष्णु स्वयं स्थितौ। शिरो ब्रह्मा गुरुः स्कन्धे ललाटे वृषभध्वजः। कर्णयोरश्विनौ देवो चक्षुषो शशिभास्करो। दृष्टेषु मरुतो देवा जिह्वायां च सरस्वती। कण्ठे च वरुणो देवो हृदये हव्यवाहनः। उदरे पृथिवी देवी सशैलो वनकानका। ककुदिद्यसनक्षत्रा पृष्ठे वैवस्वतो यमः। ऊर्वोस्तु वसवो देवा वायुर्जङ्गे समाश्रितः। आदित्यस्वाश्रितो वाले साध्याः सर्वाङ्गसन्धिषु। अपाने सर्वतीर्थानि गोमूत्रे जाह्नवी स्वयं। धृतिपुष्टिर्महालक्ष्मीर्गोमये संस्थितः सदा। नासिकायां च श्रीदेवी ज्येष्ठा वसति भामिनी। चत्वारः सागरः पूर्णा गवांभ्येव पयोधरे। खुरमध्ये सुगन्धर्वाः खुराग्रे पन्नगः श्रिताः। खुराणां पश्चिमे भागे यप्सराणां गणाः स्मृताः। श्रोणीतस्ते सुपितरो रोमलाङ्गूलमाश्रिताः। ऋषयो रोमकूपेषु चर्मण्येव प्रजापतिः। हुङ्कारे चतुरो वेदा हुं शब्दे च प्रजापतिः। एवं विष्णुमयं गात्रं तासां गोप्ता च केशवः। गवां दृष्ट्वा नमस्कृत्य कृत्वा चैव प्रदक्षिणं। प्रदक्षिणीकृता तेन सप्तद्वीपा वसुन्धरा। कामद्रोग्ध्री स्वयं कामत् दोग्धा सन्निहिता मता। गोग्रासस्य विशेषोऽस्ति हस्तसम्पूर्णमात्रतः। सत्ब्राह्मणभुक्तेन सममाहुर्युधिष्ठिर। य इदं पठते नित्यं शृणुयाद्वा समाहितः। ब्राह्मणो लभते विद्यां क्षत्रियो राज्यं रश्नुते। वैश्यो धनसमृद्धः स्याच्छूद्रः पापात् प्रमुच्यते। गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। सायं प्रातस्तु पठतां शान्तिस्वस्त्यनं महत्। अहोरात्रौ कृतः पापैस्तत्क्षणात् परिमुच्यते। फलं तु गोसहस्रेस्तु
युक्तं हि ब्रह्मणा पुरा गावो मे जाग्रतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदये सन्तु गवां मध्ये वसाम्यहम् सुरभिर्वैष्णवी माता नित्यं विष्णुपदे स्थिता गोग्रासं तु मया दत्तं सुरभिः प्रतिगृह्यताम् गावो मे मातरः सर्वाः सर्वे मे पितरो वृषाः ग्रासमुष्टिं मया दत्तं सुरभिः प्रतिगृह्यताम् फलानां गोसहस्रस्य प्रदद्यात् ब्राह्मणोत्तमे सर्वतीर्थाधिकं पुण्यम् इत्युक्तं ब्राह्मणा पुरा। नारायणं नमस्कृत्य देवीं त्रिभुवनेश्वरीं गोसावित्रीं प्रवक्ष्यामि व्यासेनोक्तं सनातनीं यस्य श्रवणमात्रेण सर्वपापैः प्रमुच्यते गवां निःश्वसितं वेदाः सषडङ्गपदक्रमाः शिक्षा व्याकरणं छन्दो निरुक्तं ज्योतिषं तथा एतासामग्रशृङ्गेषु इन्द्रविष्णु स्वयं स्थितौ शिरो ब्रह्मा गुरुः स्कन्धे ललाटे वृषभध्वजः कर्णयोरश्विनौ देवो चक्षुषो शशिभास्करो दृष्टेषु मरुतो देवा जिह्वायां च सरस्वती कंठे च वरुणो देवो हृदये हव्यवाहनः उदरे पृथिवी देवी सशैलो वनकानका ककुदित्य पृष्ठे वैवस्वतो यमः ऊर्वोस्तु वसवो देवा वायुर्जङ्गे समाश्रितः आदित्यस्वाश्रितो वाले साध्याः सर्वाङ्गसन्धिषु अपाने सर्वतीर्थानि गोमूत्रे जाह्नवी स्वयं धृतिपुष्टिर्महालक्ष्मीर् गोमये संस्थितः सदा नासिकायां च श्रीदेवी ज्येष्ठा वसति भामिनी चत्वारः सागरः पूर्णा गवां ह्येव पयोधरे खुरमध्ये सुगन्धर्वाः खुराग्रे पन्नगः श्रिताः खुराणां पश्चिमे भागे यप्सराणां गणः स्मृताः श्रोणीतस्ते सुपितरो रोमलाङ्गूलमाश्रिताः ऋषयो रोमकूपेषु चर्मण्येव प्रजापतिः हुंकारे चतुरो वेदा हुं शब्दे च प्रजापतिः एवं विष्णुमयं गात्रं तासां गोप्ता च केशवः गवां दृष्ट्वा नमस्कृत्य कृत्वा चैव प्रदक्षिणं प्रदक्षिणीकृता तेन सप्तद्वीपा वसुन्धरा कामद्रोग्ध्री स्वयं कामत् दोग्धा सन्निहिता मता गोग्रासस्य विशेषोऽस्ति हस्तसम्पूर्णमात्रतः सत्ब्राह्मणभुक्तेन सममाहुर्युधिष्ठिर
य इदं पठते नित्यं शृणुयाद्वा समाहितः ब्राह्मणो लभते विद्यां क्षत्रियो राज्यं रश्नुते वैश्यो धनसमृद्धः स्याच्छूद्रः पापात् प्रमुच्यते गर्भिणी जनयेत् पुत्रं कन्या भरतारप्माप्नुयात् सायं प्रातस्तु पठतां शान्ति स्वस्त्यनं महत् अहोरात्र कृतः पापैस्तत्क्षणात् परिमुच्यते फलं तु गोसहस्रेस्तु युक्तं हि ब्रह्मणा पुरा गावो मे जाग्रतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदये सन्तु गवां मध्ये वसाम्यहं सुरभिर्वैष्णवी माता नित्यं विष्णुपदे स्थिता गोग्रासं तु मया दत्तं सुरभिः प्रतिगृह्यताम् गावो मे मातरः सर्वाः सर्वे मे पितरो वृषाः ग्रासमुष्टिं मया दत्तं सुरभिः प्रतिगृह्यताम् फलानां गोसहस्रस्य प्रदद्याद् ब्राह्मणोत्तमे सर्वतीर्थाधिकं पुण्यम् इत्युक्तं ब्राह्मणा पुरा। नारायणं नमस्कृत्य देवीं त्रिभुवनेश्वरीं गोसावित्रीं प्रवक्ष्यामि व्यासेनोक्तं सनातनीं यस्य श्रवणमात्रेण सर्वपापैः प्रमुच्यते गवां निःश्वसितं वेदाः सषडङ्गपदक्रमाः शिक्षा व्याकरणं छन्दो निरुक्तं ज्योतिषं तथा एतासामग्रशृङ्गेषु इन्द्रविष्णु स्वयं स्थितौ शिरो ब्रह्मा गुरुः स्कन्धे ललाटे वृषभध्वजः कर्णयोरश्विनौ देवो चक्षुषो शशिभास्करो दृष्टेषु मरुतो देवा जिह्वायां च सरस्वती कंठे च वरुणो देवो हृदये हव्यवाहनः उदरे पृथिवी देवी सशैलो वनकानका ककुदिद्यसनक्षत्रा पृष्ठे वैवस्वतो यमः ऊर्वोस्तु वसवो देवा वायुर्जङ्गे समाश्रितः आदित्यस्वाश्रितो वाले साध्याः सर्वाङ्गसन्धिषु अपाने सर्वतीर्थानि गोमूत्रे जाह्नवी स्वयं धृतिपुष्टिर्महालक्ष्मीर्गोमये संस्थितः सदा नासिकायां च श्रीदेवी ज्येष्ठा वसति भामिनी चत्वारः सागरः पूर्णा गवां ह्येव पयोधरे खुरमध्ये सुगन्धर्वाः खुराग्रे पन्नगाः श्रिताः खुराणां पश्चिमे भागे यप्सराणां गणाः स्मृताः श्रोणीतस्ते सुपितरो रोमलाङ्गूलमाश्रिताः ऋषयो रोमकूपेषु चर्मण्येव प्रजापतिः
हुंकारे चतुरो वेदा हुं शब्दे च प्रजापतिः एवं विष्णुमयं गात्रं तासां गोप्ता च केशवः गवां दृष्ट्वा नमस्कृत्य कृत्वा चैव प्रदक्षिणीकृता तेन सप्तद्वीपा वसुन्धरा कामद्रोग्ध्री स्वयं कामत् दोग्धा सन्निहिता मता गोग्रासस्य विशेषोऽस्ति हस्तसम्पूर्णमात्रतः सत्ब्राह्मणभुक्तेन सममाहुर्युधिष्ठिर य इदं पठते नित्यं शृणुयाद्वा समाहितः ब्राह्मणो लभते विद्यां क्षत्रियो राज्यं रश्नुते वैश्यो धनसमृद्धः स्याच्छूद्रः पापात् प्रमुच्यते गर्भिणी जनयेत् पुत्रं कन्या भरतारप्माप्नुयात् सायं प्रातस्तु पठतां शान्ति स्वस्त्यनं महत् अहोरात्र कृतः पापैस्तत्क्षणात् परिमुच्यते फलं तु गोसहस्रेस्तु युक्तं हि ब्रह्मणा पुरा गावो मे जाग्रतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदये सन्तु गवां मध्ये वसाम्यहं सुरभिर्वैष्णवी माता नित्यं विष्णुपदे स्थिता गोग्रासं तु मया दत्तं सुरभिः प्रतिगृह्यताम् गावो मे मातरः सर्वाः सर्वे मे पितरो वृषाः ग्रासमुष्टिं मया दत्तं सुरभिः प्रतिगृह्यताम् फलानां गोसहस्रस्य प्रदद्याद् ब्राह्मणोत्तमे सर्वतीर्थाधिकं पुण्यम् इत्युक्तं ब्राह्मणा पुरा। नारायणं नमस्कृत्य देवीं त्रिभुवनेश्वरीं गोसावित्रीं प्रवक्ष्यामि व्यासेनोक्तं सनातनीं यस्य श्रवणमात्रेण सर्वपापैः प्रमुच्यते गवां निःश्वसितं वेदाः सषडङ्गपदक्रमाः शिक्षा व्याकरणं छन्दो निरुक्तं ज्योतिषं तथा एतासामग्रशृङ्गेषु इन्द्रविष्णु स्वयं स्थितौ शिरो ब्रह्मा गुरुः स्कन्धे ललाटे वृषभध्वजः कर्णयोरश्विनौ देवो चक्षुषो शशिभास्करो दृष्टेषु मरुतो देवा जिह्वायां च सरस्वती कंठे च वरुणो देवो हृदये हव्यवाहनः उदरे पृथिवी देवी सशैलो वनकानका ककुदिद्यसनक्षत्रा पृष्ठे वैवस्वतो यमः ऊर्वोस्तु वसवो देवा वायुर्जङ्गे समाश्रितः आदित्यस्वाश्रितो वाले साध्याः सर्वाङ्गसन्धिषु अपाने सर्वतीर्थानि गोमूत्रे जाह्नवी स्वयं धृतिपुष्टिर्महालक्ष्मीर्
गोमये संस्थितः सदा नासिकायां च श्रीदेवी ज्येष्ठा वसति भामिनी चत्वारः सागरः पूर्णा गवांह्येव पयोधरे खुरमध्ये सुगन्धर्वाः खुराग्रे पन्नगः श्रिताः खुराणां पश्चिमे भागे यप्सराणां गणः स्मृताः श्रोणीतस्ते सुपितरो रोमलाङ्गूलमाश्रिताः ऋषयो रोमकूपेषु चर्मण्येव प्रजापतिः हुंकारे चतुरो वेदा हुं शब्दे च प्रजापतिः एवं विष्णुमयं गात्रं तासां गोप्ता च केशवः गवां दृष्ट्वा नमस्कृत्य कृत्वा चैव प्रदक्षिणीकृता तेन सप्तद्वीपा वसुन्धरा कामद्रोग्ध्री स्वयं कामत् दोग्धा सन्निहिता मता गोग्रासस्य विशेषोऽस्ति हस्तसम्पूर्णमातृतः सत्ब्राह्मणभुक्तेन सममाहुर्युधिष्ठिर य इदं पठते नित्यं शृणुयाद्वा समाहितः ब्राह्मणो लभते विद्यां क्षत्रियो राज्यं रश्नुते वैश्यो धनसमृद्धः स्याच्छूद्रः पापात् प्रमुच्यते गर्भिणी जनयेत् पुत्रं कन्या भरतारमाप्नुयात् सायं प्रातस्तु पठतां शान्ति स्वस्त्यनं महत् अहोरात्र कृतः पापैस्तत्क्षणात् परिमुच्यते फलं तु गोसहस्रेस्तु युक्तं हि ब्रह्मणा पुरा गावो मे जाग्रतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदये सन्तु गवां मध्ये वसाम्यहं सुरभिर्वैष्णवी माता नित्यं विष्णुपदे स्थिता गोग्रासं तु मया दत्तं सुरभिः प्रतिगृह्यताम् गावो मे मातरः सर्वाः सर्वे मे पितरो वृषाः ग्रासमुष्टिं मया दत्तं सुरभिः प्रतिगृह्यताम् फलानां गोसहस्रस्य प्रदद्याद् ब्राह्मणोत्तमे सर्वतीर्थाधिकं पुण्यम् इत्युक्तं ब्राह्मणा पुरा। नारायणं नमस्कृत्य देवीं त्रिभुवनेश्वरीं गोसावित्रीं प्रवक्ष्यामि व्यासेनोक्तं सनातनीं यस्य श्रवणमात्रेण सर्वपापैः प्रमुच्यते गवां निःश्वसितं वेदाः सषडङ्गपदक्रमाः शिक्षा व्याकरणं छन्दो निरुक्तं ज्योतिषं तथा एतासामग्रशृङ्गेषु इन्द्रविष्णु स्वयं स्थितौ शिरो ब्रह्मा गुरुः स्कन्धे ललाटे वृषभध्वजः कर्णयोरश्विनौ देवो चक्षुषो शशिभास्करो दृष्टेषु मरुतो देवा जिह्वायां च सरस्वती
कंठे च वरुणो देवो हृदये अव्यवाहनः उदरे पृथिवी देवी सशैलो वनकानका ककुदीद्य सनक्षत्रा पृष्ठे वैवस्वतो यमः ऊर्वोस्तु वसवो देवा वायुर्जंगे समाश्रितः आदित्यस्वाश्रितो वाले साध्याः सर्वांगसन्धिषु अपाने सर्वतीर्थानि गोमूत्रे जाह्नवी स्वयं धृतिपुष्टिर्महालक्ष्मीर् गोमये संस्थितः सदा नासिकायां च श्रीदेवी ज्येष्ठा वसति भामिनी चत्वारः सागरः पूर्णा गवां ह्येव पयोधरे खुरमध्ये सुगन्धर्वाः खुराग्रे पन्नगाः श्रिताः खुराणां पश्चिमे भागे यप्सराणां गणाः स्मृताः श्रोणीतस्ते सुपितरो रोमलाङ्गूलमाश्रिताः ऋषयो रोमकूपेषु चर्मण्येव प्रजापतिः हुंकारे चतुरो वेदा हुं शब्दे च प्रजापतिः एवं विष्णुमयं गात्रं तासां गोप्ता च केशवः गवां दृष्ट्वा नमस्कृत्य कृत्वा चैव प्रदक्षिणं प्रदक्षिणीकृता तेन सप्तद्वीपा वसुन्धरा कामद्रोग्ध्री स्वयं कामत् दोग्धा सन्निहिता मता गोग्रासस्य विशेषोऽस्ति हस्तसम्पूर्णमात्रतः सत्ब्राह्मणभुक्तेन सममाहुर्युधिष्ठिर य इदं पठते नित्यं शृणुयाद्वा समाहितः ब्राह्मणो लभते विद्यां क्षत्रियो राज्यं रश्नुते वैश्यो धनसमृद्धः स्याच्छूद्रः पापात् प्रमुच्यते गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात् सायं प्रातस्तु पठतां शान्ति स्वस्त्यैनं महत् अहोरात्र कृतः पापैस्तत्क्षणात् परिमुच्यते फलं तु गोसहस्रेस्तु युक्तं हि ब्रह्मणा पुरा गावो मे जागृतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदये सन्तु गवां मध्ये वसाम्यहं सुरभिर्वैष्णवी माता नित्यं विष्णुपदे स्थिता गोग्रासं तु मया दत्तं सुरभिः प्रतिगृह्यताम् गावो मे मातरः सर्वाः सर्वे मे पितरो वृषाः ग्रासमुष्टिं मया दत्तं सुरभिः प्रतिगृह्यताम् फलानां गोसहस्रस्य प्रदद्याद् ब्राह्मणोत्तमे सर्वतीर्थाधिकं पुण्यम् इत्युक्तं ब्राह्मणा पुरा। नारायणं नमस्कृत्य देवीं त्रिभुवनेश्वरीं गोसावित्रीं प्रवक्ष्यामि व्यासेनोक्तं सनातनीं यस्य श्रवणमात्रेण
सर्वपापैः प्रमुच्यते। गवां निःश्वसितं वेदाः सषडङ्गपदक्रमाः। शिक्षा व्याकरणं छन्दो निरुक्तं ज्योतिषं तथा। एतासामग्रशृङ्गेषु इन्द्रविष्णु स्वयं स्थितौ। शिरो ब्रह्मा गुरुः स्कन्धे ललाटे वृषभध्वजः। कर्णयोरश्विनौ देवो चक्षुषो शशिभास्करो। दृष्टेषु मरुतो देवा जिह्वायां च सरस्वती। कण्ठे च वरुणो देवो हृदये हव्यवाहनः। उदरे पृथिवी देवी सशैलो वनकानका। ककुदिद्यसनक्षत्रा पृष्ठे वैवस्वतो यमः। ऊर्वोस्तु वसवो देवा वायुर्जङ्गे समाश्रितः। आदित्यस्वाश्रितो वाले साध्याः सर्वाङ्गसन्धिषु। अपाने सर्वतीर्थानि गोमूत्रे जाह्नवी स्वयं। धृतिपुष्टिर्महालक्ष्मीर्गोमये संस्थितः सदा। नासिकायां च श्रीदेवी ज्येष्ठा वसति भामिनी। चत्वारः सागरः पूर्णा गवां ह्येव पयोधरे। खुरमध्ये सुगन्धर्वाः खुराग्रे पन्नगाः श्रिताः। खुराणां पश्चिमे भागे यप्सराणां गणाः स्मृताः। श्रोणीतस्ते सुपितरो रोमलाङ्गूलमाश्रिताः। ऋषयो रोमकूपेषु चर्मण्येव प्रजापतिः। हुंकारे चतुरो वेदा हुं शब्दे च प्रजापतिः। एवं विष्णुमयं गात्रं तासां गोप्ता च केशवः। गवां दृष्ट्वा नमस्कृत्य कृत्वा चैव प्रदक्षिणं। प्रदक्षिणीकृता तेन सप्तद्वीपा वसुन्धरा। कामद्रोग्ध्री स्वयं कामत् दोग्धा सन्निहिता मता। गोग्रासस्य विशेषोऽस्ति हस्तसम्पूर्णमात्रतः। सत्ब्राह्मणभुक्तेन सममाहुर्युधिष्ठिर। य इदं पठते नित्यं शृणुयाद्वा समाहितः। ब्राह्मणो लभते विद्यां क्षत्रियो राज्यं रश्नुते। वैश्यो धनसमृद्धः स्याच्छूद्रः पापात् प्रमुच्यते। गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। सायं प्रातस्तु पठतां शान्ति स्वस्त्यैनं महत्। अहोरात्र कृतः पापैस्तत्क्षणात् परिमुच्यते। फलं तु गोसहस्रेस्तु युक्तं हि ब्रह्मणा पुरा। गावो मे जाग्रतः सन्तु गावो मे सन्तु पृष्ठतः। गावो मे हृदये सन्तु गवां मध्ये वसाम्यहम्। सुरभिर्वैष्णवी माता नित्यं विष्णुपदे स्थिता। गोग्रासं तु मया दत्तं
सुरभिः प्रतिगृह्यताम्। गावो मे मातरः सर्वाः सर्वे मे पितरो वृषाः ग्रासमुष्टिं मया दत्तं सुरभिः प्रतिगृह्यताम्। फलानां गोसहस्रस्य प्रदद्याद् ब्राह्मणोत्तमे सर्वतीर्थाधिकं पुण्यम् इत्युक्तं ब्राह्मणा पुरा।